ओम सर्वव्यापक सर्वशक्तिमान ग्रहों के स्वामी आदि अंत से रहित सुख वैभव यश संपदा देने वाले भगवान श्री विष्णु जी के सहस्त्र नाम का पाठ प्रतिदिन सुनने मात्र से ही हमारे जीवन के समस्त कष्टों का निवारण होता है। ओम विष्णवे नमः। यस्य श्री विष्णु सहस्त्र नाम स्तोत्रम यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्यै विष्णवे प्रभ विष्णवे नमः समस्त भूतानामादि भूताय भूव्रते अनेक रूप रूपाय विष्णवे प्रभ विष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कंकरमर्चन्तः प्रापुर्युर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मत्तः किं जपनमुच्यते जन्तु जन्म संसार बंधनात्। भीष्म उवाच जगत प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्च नित्यं भक्त्या पुरुषाव्ययं ध्यायन् स्तुवन्नमश्च यजमान स्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुमन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मदो अधिकतमो मत्तः यद भक्त्यां पुंडरीकाक्षं स्तवञ्चेन्नरः सदा। परम यो महत्तेजः परम यो महत्तपः परम यो महदभ्रम परम यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं देवतं देवतानां च भूतानां यो अव्ययः पिता यतः सर्वाणि भूतानि भवत्यादि योगागमे यस्मिस्य प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपतेः विष्णूनां सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभ्यः परगितानि तानि वच्मि भूतये। ऋषीणां सहस्रवेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेक रूप दैत्यान्तं नमामि पुरुषोत्तमम्। ओम अस्य श्री विष्णु दिव्य सहस्त्र नाम स्तोत्र महामंत्रस्य श्री भगवान वेदव्यास ऋषि अनुष्ठुप छन्दः श्री कृष्ण परमात्मा देवता आत्मयोनिः स्वयं जाति इति बीजं देवकी नंदनः षष्ठेति शक्तिः उद्भवः क्षोभुर्देवेति परमो मंत्रः शंखभ्रन्नन्दकी चक्रीत कीलकं श्री कृष्ण प्रीत्यर्थे सहस्र नाम जपे विनियोगः। अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगर्वध्यानगम्यं वन्दे विष्णु भवभयहरण सर्वलोकैकनाथं। विष्णु सहस्त्र नाम प्रारंभः। ओम विश्वं विष्णु वषटकारो भूतभव्य भवत प्रभुः भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोच्छर एव च। योगो योगविधां नेता प्रधानः पुरुषेश्वरः नारसिंह बभू श्रीमान् केशवः पुरुषोत्तमः सर्व शिवः स्थाणु भूताद्निरिध्यव्ययः
संभवो भावनो भर्ता प्रभ प्रवीश्वरः स्वयंभूशंभुरादित्यः पुष्कराचो महाश्वनः अनादिनिधनो धाता विधाता धातरोत्तमः अप्रमेयो ऋषिकेशः पदम नामो अमर प्रभुः विश्वकर्मा मन स्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिता च प्रतर्दनः प्रभूति श्रीककोधाम पवित्रं मंगलम परम ईशानः प्राणदयः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मान सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजयः सर्वेश्वरः सिद्धेः सिद्धिः सर्वाधिरच्युत वृषकप्रमेयात्मा सर्वयोग विनिःसृतः वशुरवशुमनाः सत्यः समात्मा संमितः समः अमोघः पुंडरीकाचो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा विभ्रविश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद्वानर्वीक्षसेनो जनार्दनः वेदो वेदविद व्यंगो वेदांगो वेदविद कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्ट चतुर्भुजः भ्राजष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः त्रांसुर्मोघः शुचुरुजितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्य सदा योगी वीरहा माधवो मधुः अतीन्द्रियो महामाओ महामहोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश बपुः श्रीमान में आत्मा महादिध्रक महेश्वासो महीभर्तासी निवास सताम गति है अनिरुद्ध सुरानंदो गोविंदो गोविंदाम्पति है मरीच दमनो हंस सुपर्णो भुजगोत्तम हृणय नाभ श्रुतपाह पदम नाभ प्रजापति है अमृत्य सर्वद्रकशे संधाता संधिमान स्थिर अजो दुर्मर्षण शास्त्रा विश्वतात्मा सुरारेहा गुरु गुरुतमो धाम सत्य सत्य पराक्रम है निमिषो अनिमिषः सर्गवी वाच सपतिरुदारदीह अग्नि ग्रामणी सीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रार्च सहस्रपात आवर्तनो निवृतात्मा संवृत्तः संप्रमर्दनः अह संवर्धको वर्णिर्नो धरणीधरः सुप्रसादे प्रसन्नात्मा विश्वधृक विश्वभोगविभुः शतकर्ता शतकृतः साधु जहनु नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोधरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपः सिपिदिष्टः प्रकाशनः ओज स्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः हृदयः स्पष्टाक्षरो मंत्रश्चन्द्राशोभासकर द्वितीयः अमृतांशुद्भवो भानुः शशविन्दः सुरेश्वरः औषधम जगते सेतु सत्यधर्म पराक्रमः भूत भव्य भवन्नाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रद प्रभुः युगादिकृद्युगावर्तो नेकमायो महाशनः अदृश्यो अव्यक्त रूपस्य सहस्र जिदंतजित इष्टो अविशिष्ट शिष्टस्य शिखंडी नहुषो वृषः क्रोधः क्रोधकर्ता विश्ववाहु महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान निधिरधिष्ठानम प्रमत्तः प्रतिष्ठः स्कंदः स्कंद धर्यो धुर्यो वरदो वायुवाहनः वासुदेवो बृहदानुरादेवः पुरंदरः अशोक स्तारण स्तारः सूरः शौर्यनेश्वरः
अनुकूलः शतावर्तः पदमी पदमनिमेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्वः शरीरभृत महरिद्धो वृद्धात्मा महाक्षो गणोध्वजः अतुलः सर्वो भीमः समज्ञो हविर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिजयः विच्छरो रोहितो मार्गो हे दामोदरशः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परिधि परम स्पष्ट स्तुष्ट पुष्ट शुभेक्षणः रामो विरामो वीर्यो मार्गो नेयो नयो अनयः वीरः शक्तिमत्तां श्रेष्ठो धर्मो धर्मिदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदयः प्रणवः प्रथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षयः ऋतुः सुरदर्शनः काली परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावर स्थाणु प्रमाण बीज व्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणयस्तविष्टो अभूधर्म यूपो महमा महामखः नक्षत्र नेम नक्षत्री क्षमे क्षामः समीहनः यज्ञेज्यो महेजस्य क्रतुः शत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान उत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरहतः मनोहरो जितक्रोधो वीरवाव विदारणः स्वापनः स्ववशो व्यापी नेकात्मा नेम कर्म कृत वत्सरो वत्सलो वसीरत गर्वो धनेश्वरः धर्म गोप धर्म कृत धर्मी सद सच्चरमच्चरम अविज्ञाता शयस्तांतु शूरविधाता कृतलक्षणः गवय स्थिनि में सत्वस्थ शिव भूतमेश्वरः आदिदेवो महादेवो देवेशो देवव्रतगुरुः उत्तरो गोपत्रगोप्ता ज्ञानगम्यः पुरातनः शरीरभूत बृहद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोम गो अमृतपः सोमः पुरजित पुरुषोत्तमः विनियोजः सत्य संधो दशारः सात्वतां पतेः जीवो विनियता साची मुकुंदो अमित विक्रमः अम्भो निधिरन्तात्मा महोदधिशयो अंतकः अजो महारहा स्वभावो जिता मित्र प्रमोदन है आनंदो नंदनो नंद सत्य धर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिपदे श्री दशाजक्षो महाश्रृंग कृतांतकृत महावराहो गोविंदः सुषेणः कनकांगदी गुह्यो गंभीरो गहनो गुप्तशक्र गदाधरः वेदः स्वांगो अजितः कृष्णो धृणः संकर्षणो अच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान भगानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्य शयशुगतिसत्तमः सुधनव खंडपरशुदारुणो द्रविणप्रदः देवी स्प्रक शरग द्रगव्यासो वाचस्पतिर्योनिजः त्रिशामा सामगः सामनिर्वाणं भेषजं भेषक संन्यासकृच्छमः शांतो निष्ठा शांतिः परायणमः शोभांगः शांतिदः सृष्टा गोमदः कुबलेशयः गोहितो गोपत्र गुप्ता वृषभाचो वृषप्रियः अनिर्वर्ती निव्रतात्मा संक्षेप्ता क्षेम कृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांबरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्राश्रयः स्वच्छ स्वंग शतानंदो नंदिर ज्योतिगणेश्वरः विजितात्मा अभिधेयात्मा शतकीर्त छिन्न संशयः उदीर्णः सर्वतच्छुनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अचिरस्मांचित कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अपरतिरथ प्रदमुन्नो अमित विक्रमः काल नेमिनेहा वीरः शौर्यः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामपालः कामी कांतः कृतागमः अनिर्देशविष्णुवीरो अनंतो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मण्यो ब्रह्मी ब्राह्मज्ञो ब्राह्मणप्रियः महाक्रमो महातेजा
महाकर्मा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवेः स्तव्य स्तव प्रिय स्तोत्रम स्तुति स्तोतारण प्रिय पूर्ण पूर्यता पुण्य पुण्यकृत रनामयः मनोजवस्थित करो वशुरेता वशुप्रदय वशुप्रदो वासुदेवो वशुरवशुमना हवेः सदगतिः शतकृतिः सत्ता सदभूतिः सत्प्राणः सूरसेनो यदुश्रेष्ठ सन्निवास सोयामुनः भूता वासो वासुदेवः सर्वासुरनिलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरो अथापरायतः विश्वमूर्ति महामूर्ति दीप्तमूर्ति रमूर्तिमान अनेक मूर्तिरव्यक्तः शतमूर्तिः शताननः एको नेकः शवः कः किम यतदपदनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमांगो वरंगश्चन्नांगदी वीरः विस्मय शूल्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषो द्युतिधरः सर्वशस्त्र भृतांबरः प्रग्रहो निग्रहो व्यग्रो नेक श्रृंगो गदाग्रजः चतुर्मुति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेपात समावर्तो अनिव्रतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारेहा शुभांगो लोकसारंगः सुतंत स्तंतु वर्धनः इंद्रकर्मा महाकर्मा करत कर्मा करतागमः उद्भवः सुंदरः सुंदो रत्नावय सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी स्वर्णबिन्दरक्षोभ्यः सर्वभागीश्वरेश्वरः महार्दो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रो धोदुम्बरो अश्वस्थश्चाडुरान्ध्रनिषूदनः सहस्रार्च सप्तजिव्य सप्तधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकरद्विनाशनः अणो वरहतकर्षः स्थूलो वरुणो बृहन्निर्गुणो महान् अधृतः स्वधृतः श्वासः प्रागुंशो वंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदमः आश्रम श्रवण छाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दम्यता दमः अपराजितः सर्वसहो नियंता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्य धर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृतप्रीतिवर्धनः विहायश गतिर्ज्योते सुरुचि हुत भोग विभुः रविर्विरोचन सूर्यः सविता रविलोचनः अनंतो हुत भोग्य भोक्ता सुखदो नेकजो अग्रजः अनिर्विणे सदामर्षि लोकाधिष्ठानमदभुतः सनातन समा सनातन तमः कपिलः कप्रप्ययः स्वस्तिदः स्वस्ति कृति स्वस्ति स्वस्ति भुक स्वस्ति दक्षिणः अरोद्रः कुंडली चक्री विक्रम्यूर्जित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमणाम्बरः विद्धत्वो वीतभय पुण्यश्रवण कीर्तनः उत्तारणो दोषकृत्यः पुण्यो दुह स्वप्नासनः वीरः रक्षणः संतो जीवन पर्वस्थतः अनंतरूपो अनंतश्री जितमन्यु भयापहः चतुरस्थो गंभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन्मादिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहाय प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणम प्राणनिलय प्राणभरत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्वः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभरत यज्ञकृद्धज्ञ यज्ञभोग्यसाधनः यज्ञान्तकृद्धज्ञ गुह्य मन्मनान्दैव च आत्मयोनिय स्वयं जातो वैखानः शाम गायनः
देवकी नंदनः स्रष्टा क्षितीशः पापनाशनः शंखवृन्नन्दकी चक्री शारंग धनवा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहणायुधः ओम सर्वप्रहणायुधे ओम नमः इति फलश्रुति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रेण दिव्यनाम शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यस्यापि परकीर्तियेत नाशुभं प्राप्नुयात् किंचो अहोमेत्र च मानवः वेदान्तको ब्राह्मणः सा क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चार्थमाप्नुयात् कामान वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम भक्तिमान्य शब्दोत्थाय शुच स्तदगतमानसः सहस्रं वासुदेवस्य नाम्नां येत प्रकीर्तयेत यस्य प्राप्नोति विपुलं याति प्रधान्यम् एव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति उत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विदन्ति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्धो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गणतितरत्याशु पुरुषः पुरुषोत्तमम् स्तवं नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव प्राणः सर्पाभिशोद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधिं भयं नेपो वजायते एवं स्तब्धीयानाः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखं शान्त्यै श्रीधृते स्मृतेः कीर्तिवेह न क्रोधो न च मात्सर्यं न लोभो न शुभां मतिः भवन्तः कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सचन्दार्क नक्षत्राः खं दिशो भूर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वशयचोरगच्छसराक्षसं जगद्वश वर्ततेदं कृष्णस्य च सचराचरम् इन्द्रियाणि मनोबुद्धिं सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषः पितरो देवा महाभूतान् धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदाः शास्त्राणि विज्ञानमेत सर्वं जनार्दनात् एको विष्णुमहद्भूतं पृथग् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभोगव्ययः एमं स्तवं भगवतो विष्णुव्यासेन कीर्तितं पठेद्य इच्छेत पुरुषः श्रेयः प्राप्नु सुखानि च विश्वेशर्मजं देवं जगतः प्रभवाभ्यं भजन्ति ये पुष्कराचं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यामानाशासन के पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णु सहस्रनाम स्तोत्रम संपूर्णम्। महात्म्य पदम पत्र विशाला च पदम नाभम सुरोत्तमं भक्तानाम अनुरक्तानां त्राता भवजनार्दनम्। भगवान उवाच यो मां नाम सहस्रेण स्तुतिमिच्छसि पाण्डव सोऽहमेकेन श्लोकेन स्तुति एव न संशयः। नमो स्वतन्ताय सहस्ररूपाय ये सहस्रपादाच्छिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि योगधारणे नमः। नमः कमलनाभाय नमस्ते जलशायने नमस्ते केशवान्त वासुदेव नमस्तुते। वासनाद वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमस्तुते। नमो ब्राह्मणदेवाय गोब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रतिगच्छतु।
एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः कोपतं तं बेजानीयात गोविन्दरहितागमम् सर्ववेदेषु यत पुण्यं सर्वतीर्थेषु यत फलं तत्फलं संवाप्नोति स्तुत्वा देवजनार्दनं यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेकालं वा क्रूरं सर्वव्यापोहते दिहन्ते रिपवस्त सौम्याः सर्वे सदा ग्राहाः विलीयन्ते च पापान् स्तवे अस्मिन् प्रकीर्तिते येन ध्यातः श्रुतो येन येयानं पठितः स्तवः दत्तानि सर्वदानानि सुराः सर्वे समर्चिताः इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योधिते द्वादश्यां मम सन्निधौ सन्निधति पापानि कल्पकोटि शतानि च अस्वसन्निधौ पार्थ तुलसी सन्निधौ तथा पठेन्नाम सहस्रम तो गवां कोटिं फलं लभेत शिवालये पठे नित्यं तुलसी वन स्थितः नरो मुक्तिं मवाप्नोति चक्रपाणेर्वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः।